व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्धते एतस्य महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य व्याख्यानं प्रचलति। अद्य चटकाया ऐरक आर्गुदीचां क्षुद्राभ्यो वा ढकिलोपः मातृश्वशुश्च राजश्वशुरादियत् व्यंसपत्ने एतेषां सूत्राणां व्याख्यानं भवति। तत्रादौ सूत्रमस्ति चटकाया ऐरक इति सूत्रविषये काशिकाकारः वदति चटकायाः अपत्ये ऐरक प्रत्ययः भवति। अर्थात चटका इति शब्दात् षष्ठ्यन्तात् अपत्ये अर्थे ऐरक प्रत्ययः भवति। चटकायाः अपत्यं पुमान् इति विग्रहे ऐरक प्रत्यय कृते सति चाटकैरः इति रूपं निष्पद्यते। चटकाच्चेति वक्तव्यम् इत्यविवार्थकम्। तेन न केवलं चटका शब्दात् अपितु चटक शब्दादपि अपत्यार्थे ऐरक प्रत्ययः भवति। चटकस्य अपत्यं पुमान् चाटकैरः इत्यपि सिद्ध्यति। एवं तत्र उच्यते स्त्रियाम् अपत्ये लुग् वक्तव्यः। यदा अपत्यं स्त्री भवति चेत् तर्हि तत्र ऐरक प्रत्ययस्य लुग् भवति। अनेन वार्तिकेन स्त्रियाम् अपत्ये तत्र भीतस्य ऐरक प्रत्ययस्य लुग् भवति। यथा चटकायाः अपत्यं स्त्री इति विग्रहे चटका शब्दात् ऐरक प्रत्यय कृते पुनः अनेन वार्तिकेन तस्य प्रत्ययस्य लोपे कृते सति चटका इत्येव रूपं भवति। एवं रीत्या एतस्य व्याख्यानं भाष्ये समागतम् नारायण काशिका ग्रंथे समागतं, क्षम्यताम्। अत्र भाष्यग्रन्थे एतत् सूत्रं व्याचक्षाणः भाष्यकारः वदति। तत्र पूर्वं वर्तते एकः वार्तिकविशेषः चटकायाः पुल्लिङ्गनिर्देशः। चटकायाः पुल्लिङ्गेन निर्देशः कर्तव्यः। इहापि यथा स्यात् चटकस्य अपत्यं चाटकैरः। अर्थात् सूत्रं यद्वर्तते चटकाया ऐरक तत्र चटकस्य चटकात् ऐरक इति वक्तव्यं भवति। तेन किं स्यात् अत्र चटक शब्दाद्यपि स्यात् स्त्रीत्वविवक्षायां पुल्लिङ्गादपि स्यात् इति धिया अयं प्रश्नः एतस्य वर्तते। चटकायाः पुल्लिङ्गे निर्देशः चटकायाः पुल्लिङ्गे निर्देशः कर्तव्यः। इहापि यथा स्यात् चटकस्य अपत्यं चाटकैरः। प्रश्नः भवति यदि पुल्लिङ्गे निर्देशः क्रियते चटकायाः अपत्यं चाटकैरः इति न सिद्ध्यति। यतोहि स्त्रीलिङ्गे अयं तत्र प्रयोगः सिद्धः तत्र साधनीयः भवति। पुल्लिङ्गनिर्देशः चटकायाः अपत्यं पुमान् चाटकैरः इति रूपं न भवितुमर्हेत् इति कृत्वा अत्र स्त्रीलिङ्गनिर्देशः आवश्यकः वर्तते इति कथनस्य आशयः। तदा उच्यते तत्र कश्चन न दोषः। यतोहि एका परिभाषा भवति प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम्। पुल्लिङ्गनिर्देशे सति चटकस्य अपत्यं पुमान् चाटकैरः इत्येव स्यात्।
चटक तत्र चटका शब्दस्यापि चटक शब्देन ग्रहणं स्यात् यतो हि तत्र नियमः भवति प्रातिपदिक ग्रहणे लिंग विशिष्टस्यापि ग्रहणं तत् प्रातिपदिक भवति चटक इति तेन लिंग विशिष्टः यः चटका इति शब्दः तस्यापि ग्रहणं स्यात् तेन चटकायाः अपत्यं चटकस्य वा अपत्यं पुमान् चाटकैरः इत्येव रूपं सिद्धेत् न कश्चन दोषः इति भाष्यस्य आशयः प्रातिपदिक ग्रहणे लिंग विशिष्टस्यापि ग्रहणं भवति इत्येवं भविष्यति एवं रूपेण अत्र अयं विचारः कृतः वर्तते तस्य विचारस्य विषये तत्र स्वयमेव एतत् वार्तिकम् अत्र कल्पितं वर्तते काशिकाकारेण चटकाच्चेति वक्तव्यम् अनेन यतो चटकायाः पुल्लिङ्गनिर्देशः इति वार्तिकस्यैव स्वरूपं परिकल्प्य अत्र काशिकाकारः चटकाच्चेति वक्तव्यम् इति वार्तिकम् अत्र अनुमितवान् अग्रे तत्र वार्तिकं भवति स्त्रियाम् अपत्ये लुग् वक्तव्यः यत्र चटकायाः अपत्यं स्त्री इति विग्रहः भवति तत्र यः ऐरक प्रत्ययः तस्य लुग् भवति चटकायाः अपत्यं चटकाय अत्र विषये नागेशः उद्योते लिखति स्त्री रूपे अपत्ये इत्यर्थः चटकायाः अपत्यं स्त्री चटका इत्यत्र लुक् तद्धित् लुक् इत्यनेन टापः लुकि अर्थभेदेन लक्ष्यभेदात् पुनश्टाप् अजादिषु चटक शब्दपाठाच्च न जातिलक्षणगीश अत्र जातिलक्षणगीशे तो चटक शब्दस्य अजादिगण पाठः वर्तते तेन अत्र अष्टाप्तिरष्टापि वृत्ति चटका इति भवति तो एवं रीत्या अत्र भाष्ये एतस्य सूत्रस्य व्याख्यानं जातम् अग्रे सूत्रं भवति आरगुदीचाम् आरगुदीचाम् इति सूत्रस्य व्याख्यानं काशिकाकारः भवति गोधा यतो हि तस्मात् सूत्रात् प्राक् गोधाया ढ्रक् इति सूत्रं वर्तते तस्मात् सूत्रात् गोधाया इत्यस्य अनुवृत्तिर्भवति तेन अर्थः भवति आरगुदीचाम् इति सूत्रस्य गोधायाः अपत्ये उदीचाम् आचार्याणां मतेन अत्र आरक प्रत्ययः भवति तो अत्र आरक प्रत्ययः गोधायाः अपत्यं पुमान् गौधारः गोधा शब्दात् तत्र आरक प्रत्ययः भासंज्ञायां जातायां तत्र धा घटकस्य आकारस्य यस्य इत्यनेन लोपे आदिवृद्धौ सत्यां वर्णसम्मेलनेन गौधार इति रूपं भवति अथ च अत्र यदा ढ्रक प्रत्ययः तथा गौधेरः उदीचाम् आचार्याणां मते अत्र आरक प्रत्ययः भिन्नाचार्याणां मते अत्र ढ्रक प्रत्ययः ढ्रक प्रत्यय गौधेरः इति आरक प्रत्यय गौधार इति एवं रूपेण अत्र रूपद्वयम् एतस्य सिद्ध्यति अत्र प्रश्नः भवति आरगुदीचाम् इत्यत्र उदीचाम् आचार्याणां मतेन इति कथम् उक्तं तत्र उच्यते आचार्यग्रहणं पूजार्थं अर्थात् सम्मानार्थं वचन सामर्थ्यादेव पूर्वेण समावेशः भविष्यति आरग वचनम अनर्थकम रका सिद्धत्वात् ज्ञापकम त्वयम अन्येभ्योऽपि भवति जाडारः पाण्डारः अत्र प्रश्नः भवति अत्र वचन सामर्थ्यादेव पूर्वेण समावेशः भविष्यति वचन पूर्वेण समावेशः भविष्यति यत् पूर्वेणैव तत्र कार्यं स्यात् अत्र पृथक्तया आरग वचनं किमर्थं यतो हि अत्र रक प्रत्यय कृते सत्यपि सिद्ध्यति तो गोधारक तत्र आरक प्रत्ययस्य विधानस्य का आवश्यकता रक इत्येव सिद्ध्यति तत्र ज्ञापकं भवति अन्येभ्योऽपि भवति तत्र आरक इति प्रत्ययः यस्य यस्य रूपं वर्तते तद् व्यर्थं सद् ज्ञापकं भवति अन्येभ्योऽपि भवति तेन जाड शब्दात् जड शब्दात् पंडा शब्दात् भवति जाडारः पाण्डारः इति रूपं भवति जडस्य अपत्यं जाडारः पुण्डायाः अपत्यं पाण्डारः एवं एतस्य व्याख्यानं काशिकाग्रन्थे समागतम् अत्र भाष्येऽपि कश्चन विचारः भवति आरगुदीचाम् इति सूत्रे आरग वचनम् अनर्थकं रका सिद्धत्वात् अर्थात् आरग इति न करणीयम् तत्र रक इत्येव करणीयम्
रक् इति कृते सति अपि गोधारः इति रूपं स्यादेव। किमर्थं तत्र आरक् इति वचनं? रक् इति कृते तत्र लाघवं भवति। आरक् वचनं किं कारणं? रका सिद्धत्वात् गोधा आकारान्तात् रक् च प्रत्ययः तेन गोधारा इति सिद्ध्यति। एवं तर्हि सिद्धे से यदा आरकं शास्ति तद्ज्ञापयति आचार्य अन्येभ्योऽपि अयं प्रत्ययः भवति। किमेतस्य ज्ञापने प्रयोजनं? मौण्डारः, मुण्ड शब्दात् मौण्डारः, जडि शब्दात् जण्ड शब्दात् जाण्डारः, पंड शब्दात् पाण्डारः। एतेषां विसिद्धिः स्यात् चेत् आरक् इति न स्यात्, तर्हि एतेषां सिद्धिः न भवितुमर्हति। अतः अत्र एतेषां तत्र आरक् वचनम् आवश्यकं वर्तते। एवं रूपेण एतस्य व्याख्यानं भगवता भाष्यकारेण विहितम्। अग्रे सूत्रं वर्तते क्षुद्राभ्यो वा। क्षुद्राभ्यो वा इति सूत्रविषये काशिकाकारः वदति अत्रापि गोधाया ढ्रक् इति सूत्रात् ढ्रक् इत्यस्य अनुवृत्तिः ढ्रक् अनुवर्तते। तत्र प्रश्नः भवति ढ्रक् इति कथम् अनुवर्तते इति सूत्रात् प्राक् तु आर्गुदीचाम् इति सूत्रं वर्तते। तस्मात् आरक् प्रत्ययस्य अनुवृत्तिः करणीया। किमर्थं ढ्रक् इति प्रत्ययस्य इति प्रश्नः भवति। तो ढ्रक् अनुवर्तते न आरक्। तत्र कारणं तत्र समाधानं द्विविधं भवितुमर्हति। प्रथमं समाधानं वर्तते यत् यादृशः प्रयोगः भवति अन्वाख्यानाय तादृशः एव प्रत्ययः अनुवर्तते इति एकं समाधानम्। अपरं समाधानं भवति यत् आर्गुदीचाम् इति उदीचां मते वर्तते, न तु सर्वत्र एतस्य स्वरूपं भवति इति कृत्वा अत्र केवलं समेषां सामान्येन प्रत्ययविधानाय अत्र ढ्रग् गोधाया ढ्रग् इति सूत्रात् ढ्रग् इति तत्र अनुवर्तते। अतएव अत्र क्षुद्र इति शब्दस्य किं तात्पर्यं? क्षुद्राः अंगहीनाः शीलहीनाश्च। ये अंगहीनाः सन्ति, ये शीलहीनाः सन्ति, ते अत्र क्षुद्र शब्देन गृह्यते। अधर्मेण तदभिधायिन्यः स्त्रीलिंगाः प्रकृतयः निर्दिश्यन्ते। अधर्मेण तद अभिधायिन्यः, अधर्मेण तदाभिधिन्याः ये स्त्रीलिंगाः शब्दाः ते प्रकृतयः निर्दिश्यन्ते। एवं भूताः प्रकृतयः अत्र ज्ञापन्ते क्षुद्रा शब्दात्। तो क्षुद्राभ्यः अपत्ये ढ्रक् भवति, अर्थात क्षुद्र वाचिनाः वाचिन्यः याः प्रकृतयः वर्तन्ते तेभ्यः तादृश प्रकृति रूपेभ्यः शब्देभ्यः अत्र ढ्रक् प्रत्ययः भवति। यदा अत्र काण शब्दः वर्तते, तो काण शब्दात् अत्र ढ्रक् काणस्य अपत्यं पुमान् इति विग्रहः ढ्रक् भवति। ढ्रक् इति ढा इत्यस्थाने ए अस्था, ए आदेशः, तो ए य र इति भवति। अत्र यकारस्य लोपे कृते सति ए र इत्येव सिद्ध्यति। काणघटकस्य णघटकः यः अकारः तस्य लोपे वर्णसम्मेलने काणेर। यतोहि एतत् सूत्रं विकल्पेन ढ्रक् प्रत्ययं विधाति। अच्छा ढक् प्रत्ययस्य अयम् अपवादः इति कृत्वा पक्षे अत्र ढक् प्रत्ययः भवति। तेन काणेरः काणेयः, दासेरः दासेयः इति रूपद्वयम् उभयत्र सिद्ध्यति। पितृ स्वशुश्च क्षम्यतां। तो एवं रूपेण अत्र विचारः काशिकाग्रन्थे क्षुद्राभ्यो इति सूत्रे जातः। अत्र भाष्येऽपि अयमेव तत्र संक्षेपेण विचारः भवति। क्षुद्राभ्य इत्युच्यते का क्षुद्रा नाम अनियत पुंस्का अंगहीना वा। अनियत पुंस्का यस्य पुंस्त्वं नियतं न भवति एवं अनियत पुंस्का अंगहीना एते अंगहीना वा। एते अत्र वा इति शब्दः अत्र चार्थे भवति इति प्रदीपकारः कथितवान्। तेन अनियत पुंस्काः एवं भूताः ये
या तत्र सन्ति मने नपुंसकाः इति वक्तव्यं भवति, अन्यपुंसकाः ते भवन्ति, अङ्गहीना ये सन्ति तेषाम् अत्र ग्रहणं भवति। एते क्षुद्रशब्देन उच्यन्ते। एवं रूपेण व्याख्यानम् एतस्य सूत्रस्य जायते। अग्रे तावत् सूत्रं भवति ढकिलोपः। ढकिलोपः इति सूत्रस्य विषये तत्र काशिकाकारः भवति पितृश्वसुरपत्य प्रत्यये ढकि परतः लोपः भवति पैतृश्वसेयः कथं पुनरिह ढक् प्रत्ययः एतदेव ज्ञापकं ढको भावस्य। वस्तुतः ढकिलोपः इत्यस्मात् सूत्रात् प्राक् पितृश्वसुक्षण इति सूत्रं भवति। एतत् सूत्रं पितृश्वश्री शब्दात् अपत्यर्थे क्षण प्रत्ययस्य विधानं भवति। ढगिलोपः इति सूत्रं किं करोति? पितृश्वश्री शब्दात् अपत्य प्रत्यये ढकि परतः लोपः भवति। यथा अत्र पितृश्वश्री तत्र पितृश्वश्रु इति शब्दः भवति। तो अत्र पितृश्वश्री शब्दः, पितृश्वश्री इति शब्दात् अत्र पितृश्वशुः अपत्यं पुमान् इति विग्रहे अत्र ढक प्रत्ययः भवति। ढक प्रत्यये सति अत्र किं जायते? ढकिलोपः इति सूत्रेण पितृस्वश्री घटक इत्यत्र श्री घटकः यः ऋकारः तस्य लोपः भवति। ढ स्थाने एक कृते सति अत्र पितृश्वसेयः इति रूपं जायते। एवं रूपेण एतस्य व्याख्यानं भवति। अत्र प्रश्नः भवति, अत्र ढग प्रत्ययः केन भवति? एतद् विषये कथनीयम्। अत्र स्त्रीभ्यो ढक् इति सूचयति। पितृश्वश्री इति शब्दः पितृभगिनीवाची वर्तते, स्त्रीलिङ्गः। स्त्रीभ्यो ढक् इति ढक् प्रत्ययः प्राप्तः भवति। ढक् प्रत्ययः भवति, विहितः भवति। तस्मिन् ढक् प्रत्यये परे स्वश्री घटकः यः ऋकारः तस्य लोपे कृते सति पैतृश्वसेयादि वृद्धौ सत्यां स्वरूपं भवति। तो कथं पुनः इह ढक् प्रत्ययः? अत्र ढक् प्रत्ययः कथं ग्रहणं भवति? एतदेव ज्ञापकं ढको भावस्य। एतत् सूत्रमेव ज्ञापयति अत्र ढक् प्रत्ययः एव भवति, कश्चित् अन्यः प्रत्ययः न भवति इति अत्र। अन्यथा पितृश्वश्रापि क्षण प्रत्ययः स्यात्। यतो हि पितृश्वश्री शब्दात् क्षण प्रत्ययः तत्र स्वीकृतः वर्तते पृथक् सूत्ररूपेण। पुनः अत्र कथं तत्र पितृश्वश्रियः इति भवति तस्मिन् विषये अत्र एतद् उच्यते सामान्येन। अत्र एतद् विषये भाष्यकारः कथयति केन विहिते पितृश्वशुः ढक् लोपः इत्युच्यते। अर्थात् ढक् प्रत्ययस्य विधानं केन सूत्रेण भवति? यद्भवान् ढक् प्रत्यये परे पितृश्वशुः इत्यत्र अन्त्यस्य लोपं विदधाति तत्रुच्यते एतदेव ज्ञाप्यते पितृश्वशुर्ढक् इति। अर्थात् ढक् प्रत्ययस्य विधायकं किमपि सूत्रं नास्ति चेदुच्यते स्त्रीभ्यो ढक् इति स्यात्। तर्हि अत्र यत् सूत्रं वर्तते पितृश्वशुक्षण इत्यनेन क्षण प्रत्ययेन तस्य बाधः स्यात् तथा क्षण ढक् प्रत्ययः स्यादेव नहीं। किन्तु ढकिलोपः इति सूत्रेण यः ढक् प्रत्यये परे पितृश्वश्री शब्दस्य अन्त्यस्य लोपं शास्ति अनेन ज्ञायते अत्र क्वचित् कदाचित् ढक् प्रत्ययोपभवति। अतएव एतदेव ज्ञाप्यते पितृश्वशुर्ढक् इति यदं ढकि लोपं शास्ति। एवं रूपेण अत्र भवति। तेन अत्र अनेन ज्ञापकेन स्त्रीभ्यः इत्यर्थग्रहणे इत्येन ज्ञाप्यते
तेन ज्ञापका तत्र स्त्री ढक् ढक् प्रत्ययः इति वक्तव्यम्। अग्रे तावत् सूत्रं भवति मातृश्वशुश्च। मातृश्वशुश्च इति सूत्रविषये अत्र काशिकाकारः वदति पितृश्वशुः इत्येतत् अपेक्षते पितृश्वशुर यदुक्तं तन्मातृश्वशुरपि भवति क्षण प्रत्ययो ढक् लोपश्च। अर्थात पितृश्वश्री शब्दात् यत् कार्यं भवति तत् कार्यं मातृश्वश्री शब्दादपि भवति। पितृश्वश्री शब्दात् यथा क्षण प्रत्ययः भवति एवमेव ढक् प्रत्यय विहिते तस्य तत्र अन्त्यस्य लोपः भवति। एवमेव मातृश्वश्री शब्दादपि चकारात् पूर्वं क्षण प्रत्ययः भवति। पक्षे अत्र ज्ञापकात् ढक् सति तत्र अन्त्यस्य लोपः भवति। तेन अत्र रूपद्वयं सिद्ध्यति। तत्र मातृस्वश्रियः स्वश्रियः मातृश्वसेयः इति रूपद्वयम् एतस्य सिद्ध्यति। इत्थम् एतस्य व्याख्यानम् अत्र काशिकाग्रन्थे विहितं मातृश्वशुश्च इति सूत्रस्य। अत्र भाष्यकारः तत्सूत्रे विषये ढकि लोप इत्युच्यते तत्र इदं न सिद्ध्यति मातृस्वश्रियः ढकि लोप इति उच्यते तर्हि अत्र मातृस्वश्रियः इति रूपं न सिद्ध्यति। उच्यते नैष दोषः एवं वक्ष्यामि पितृस्वशुक्षण ढकि लोपः ततो मातृस्वशुश्च। तत्र एवं एतस्य व्याख्या अस्माभिः विधातव्या भवति। यत्र पितृश्वश्रु शब्दात् यथा क्षण प्रत्ययः भवति पक्षे तत्र ढकि प्रत्यय सति तत्र अन्तस्य लोपे लोपो भवति तथैव मातृश्वश्री शब्दादपि पूर्वं क्षण प्रत्ययः तेन मातृस्वश्रियः इति रूपं जायते। अनन्तरं ढकि प्रत्यय अन्त्यस्य लोपे कृते सति तत्र मातृस्वसेयः इति रूपं भवति। तो एवं उभयोः प्रयोगयोः सिद्धि भवति। अनया रीत्या मातृश्वशुः इति शब्द विषये यद् उक्तं वर्तते तत्सर्वं मातृस्वश्री शब्दादपि भवति इति एतस्य तात्पर्यं मया। तर्हि किं किं कार्यं वर्तते तो पूर्वं क्षण प्रत्यय अनन्तरं ढकि लोपे लोपकार्यं वर्तते। एवं रूपेण रूपद्वयस्य सिद्धिर्जायते इति भगवता भाष्यकारेण प्रमाणितम्। अग्रे तावत् सूत्रं भाष्ये भवति राजश्वशुराद् यत् इति सूत्रं वर्तते। एतत् सूत्रं किं करोति इति विषये काशिका ग्रन्थः वदति राजन् शब्दात् श्वशुर शब्दाच्च अपत्ये यत् प्रत्ययः भवति। अर्थात् राजन् शब्दात् श्वशुर शब्दात् अपत्यार्थे यत् प्रत्ययः। राज्ञः अपत्यं पुमान् राजन्यः एवमेव श्वशुरस्य अपत्यं पुमान् श्वशुर्यः यथाक्रम अणयोः अपवादः। अतः राजन शब्दात् तत्र अण् प्रत्ययः प्राप्तः आसीत् श्वशुर शब्दात् इय प्रत्ययः प्राप्तः आसीत्। तो प्रत्ययद्वयम् अपवादत्वेन प्रबाध्य अत्र यत् प्रत्ययः भवति तेन राजन्यः श्वशुर्यः इति रूपद्वयम् अत्र एवं प्रयोगद्वयं सिद्ध्यति। राज्ञः अपत्ये जातिग्रहणम् इति वार्तिकं काशिकाकारः वदति यत् राज्ञः इत्यनेन यः कश्चन राजः सर्वेषां राज्ञां ग्रहणम् अत्र तथा नास्ति। यद् भिन्नजातीयः कश्चन राजा हो तस्य ग्रहणम् अत्र न भवति अपितु राजन शब्देन जातिग्रहणं वर्तते। अर्थात् सामान्येन राजा कः भवति क्षत्रियः भवति इति कृत्वा अत्र राजन शब्दः क्षत्रियवाचकः वर्तते। राजन्यो भवति क्षत्रियश्चेत् चेत् क्षत्रियाणास्तर्हि राजनः इति राजनः अन्यः। एवं रूपेण अत्र प्रयोगद्वयं सिद्ध्यति। राजनः इति भवति राजनः अत्र तत्र अन् इत्यस्य प्रकृतिभावः भवति अण् प्रत्ययः भवति न राजनः इति भवति। अनः इति सूत्रात् तत् प्रकृतिभावतेन अत्र तत्र अल्लोपन इति सूत्रेण अनकारस्य लोपः न भवति इति अत्र राजनः इति रूपस्य विषये विचारः भवति। अत्र सूत्रे भाष्यग्रन्थः कः कथयति किं कथयति इति विचारयामः। राज्ञोपत्ये जातिग्रहणम् इति प्रथमं वार्तिकं वर्तते। अर्थात् राज्ञः अपत्ये विषये
तत्र जाति ग्रहणं कर्तव्यं भवति राजन्यो नाम जातिः अर्थात यत्र क्षत्रिय वाची अर्थः यदा अभिप्रेतः भवति तदा राजन शब्दात् अपत्यार्थे अत्र यथ प्रत्ययः तेन तस्य राजन्यः नाम क्षत्रियः अतएव तस्तादृशः प्रयोगोऽपि वर्तते यदा ब्राह्मणो समासीत् बाहुराजन्यः कृतः यत्र राजन्यः इति शब्दस्य पाठः वेदे समागतः एवं रूपेण राज्ञः अपत्ये जातिग्रहणं कर्तव्यं राजन्यः नाम जातिः क्वमाभूत् तत्र यत्र जाति भिन्नः अर्थः यत्र वर्तते तत्र राजनः इति भवति वैश्ये शूद्रे वा राजापत्ये राजन शब्द प्रयोगः भवति तत्र राजनः इति भवति तत्र राजन्यः इति प्रयोगः न भवति वैश्ये शूद्रे इत्यादि एवं रूपेण अत्र भगवता भाष्यकारेण एतत् सूत्रस्य व्याख्यानं विहितं वर्तते अग्रे तावत् सूत्रं भवति भाष्ये व्यंसपत्ने सपत्न शब्दः अत्र शत्रुपर्यायः काशिकाकारः वदति सपत्न शब्दः अत्र शत्रुपर्यायः शब्दान्तरम् अभितुपन्नमेव अत्र शब्दान्तरं वर्तते अर्थात् यः सपत्नवाची शब्दः भिन्नः तस्य तस्मात् भिन्नः अर्थः वर्तते से अथ च अभ्युत्पन्नमेव अत्र अयं शब्दः ग्राह्यः सपत्नी शब्दात् अपरे अकारम इव अर्थे निपातयन्ति अत्र सपत्न शब्दः कथं भवति तो सपत्नी शब्दात् अपरे अकारम इवार्थे तो सपत्नी इव इति सपत्नः एवं रूपेण अत्र अप्रत्ययं केचन वदन्ति इति अप्रत्ययः अत्र वर्तते सपत्नीव इति सपत्नः अत्र इवार्थे अप्रत्ययः भातृशब्दात् व्यन् प्रत्ययो भवति समुदाये चेद अमित्रः सपत्नः उच्यते भ्रातृशब्दात् व्यन् प्रत्ययः भवति समुदायेन चेद अमित्रः सपत्नः उच्यते अर्थात यदा कश्चन भ्रातृशब्दः भवति तत्र व्यन् प्रत्ययः भवति समुदायवाचित्वेन तदा यदा सः अमित्रः भवति अर्थात यदा स्वकीयं तत्र ज्येष्ठभ्रातरं वा द्वेष्टि तदा सः सपत्नः सः भ्रातोऽपि उच्यते अपत्यार्थः अत्र नास्त्येव अत्र अपत्यार्थः नास्ति पापना भ्रातृव्येण भ्रातृव्यः कण्टकः तो अत्र सपत्नरूपेण भ्रातृव्यः भ्रातुः जातः भ्रातृव्यः तो पापना अतएव अत्र भ्रातृव्य इत्यनेन तत्र सपत्नत्वेन उच्यते पापना भ्रातृव्येण भ्रातृव्यः कण्टकः एवं रूपेण प्रयोगः कश्चन अत्र वर्तते तो इत्थम् अत्र एतत् सूत्रं व्याख्यातं भवति काशिका ग्रन्थे अत्र भाष्यकारः किं वदति भाष्यदृष्ट्या वयं विचारयामः व्यन वचनम अनर्थकं प्रत्ययार्थाभावात् अत्र व्यन प्रत्ययः यः वर्तते व्यन प्रत्यय विधानं यत्र व्यन सपत्ने सूत्रं वर्तते तत् अनर्थकम् अर्थात् निष्प्रयोजनं भवति कथं प्रत्ययार्थाभावात् तादृश प्रत्ययार्थः कुत्रापि लभ्यते नहीं व्यन वचनम अनर्थकं किं कारणं प्रत्ययार्थाभावात् प्रत्ययार्थः नास्ति किमिदं प्रत्ययार्थाभावात् प्रत्ययार्थाभावात् इति कथनस्य कः आशयः अपत्यार्थाभावात् प्रत्यार्थः यतो हि अत्र अपत्यार्थस्य प्रसंगः तर्हि अपत्यार्थस्तु अत्र न भवति अपत्यार्थाभावात् तत्र व्यन् वचनम् अत्र अनर्थकं जायते अपत्यम् इति वर्तते अनपत्ये चापि सपत्ने भ्रातृव्य शब्दः वर्तते पापना भ्रातृव्येण इति तादृशः प्रयोगः वर्तते अतः अत्र कथम् अपत्यग्रहणं वर्तते तो अत्र भ्रातृव्य शब्दः सर्वस्मिन् सपत्ने इष्यते न हि सर्वः सपत्नः भ्रातुः अपत्यम् इति अपत्यलक्षणस्य प्रत्यार्थस्य अत्र अभावः वर्तते भाष्यकारः एतस्य समाधानं वदति अस्तु तावत् यद् अपत्यं सपत्नश्च तत्र भ्रातृव्यः यत् अपत्यमपि वर्तते सपत्नोऽपि भवति तादृशः भ्रातृव्यः
कथम पापना भ्रातृव्येण इति प्रयोगः कथम स्यात् तर्हि उच्यते उपमानाद् इदं सिद्धं भ्रातृव्य इव भ्रातृव्यः एवं कश्चन प्रतीयते यदि भ्रातृव्यः नास्ति किन्तु भ्रातृव्य इव वर्तते तथापि सः शत्रुः भवति तस्य कृते अयं प्रयोगः वर्तते इति एतस्य आशयः अत्र अस्तु तावत् इति प्रतीकमादाय कैयटः अपि भवति विरोधाभावेन सपत्नः सपत्नापत्यार्थः न बाध्यते न समुदायार्थः सपत्नः प्रकृतिप्रत्यार्थस्य प्रकृतिप्रत्यार्थयोः त्यागप्रसङ्गात् न च गत्यन्तर संभवे तत्त्यागयुक्तः इति भावः येनेन अत्र भ्रातुः अपत्यम् उपमान भ्रातृभ्यः अथ च एवं रूपं भवति यत्र पापना भ्रातृभ्येण अत्र सपत्न विषये भवति तत्र भ्रातृभ्य इव भ्रातृभ्यः इति विषये तस्य प्रयोगः भवति एवं अयं तत्र विचारः एतस्य सूत्रस्य विषये भगवता भाष्यकारस्य वर्तते अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारत।